मसुरक्षयकारिबोधे किं चाहुवेषु धरितानि तवादियानि स्कुवस्य देवसुरदेवगणालिकेशो हेतुस्तमस्तजगतां त्रिगुणाभ्यदोषैर्नाज्ञायसे हरिहराद्दिवे तप्यवारा सर्वाश्रया किलमिदं जगदंशभूता मव्याकृता हि परमा प्रकृतिस्त्वमाध्या यस्या समस्तसुरता सुमदीरणेन तृप्तिं मयाति सकलेषु मकेषु देवी स्वाहाति वै पितृगणस्य चतुर्थ्यहेतोर्त्यार्यसे त्वमत एव जनैस्वदा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्वामभ्यस्यसे स्मीयतेन्द्रिया आतत्वसारे मोक्षातिर्मुनिवीरास्ता तमस्तदोषे विद्यासिता भगवती परमा हि देवी शब्दात्मिका सुविमराज्ञ दुषां निदाना बुद्धितरम्य पदपाटपतां तसाम्ना देवित्रयी भगवती भवपावनाय वार्ताति सर्वजगतां परमार्त्यहन्ति वेदासि देवी विदिता किल शास्त्रसारा दुर्गासि दुर्गभवसागरा नौरसंगा श्रीखैटबारी हृदयैककृतादिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईशः सह समतुलं परिपूर्णचन्द्रा बिम्बानुकारी कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहुतमातरुषा तथापि उग्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं त्रिपुटीकराला मुग्धश्च शान्तदुर्जवि यन्न सद्या प्राणान्मुमोच महिषस्तदितीव चित्रं तैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाया सत्यो विनाशेति कोपवती कुलानि विज्ञातमेतदुदनेव यदस्तमेता नीथं बलं सुविपुलं महिषासुरस्य ते सन्मता जनपदेषु धनानि तेषां न च सीदति बन्धवर्धा धन्यासय एव निवृतात्मज वृत्यदारा येषां सदाभ्युदयता भवे भवती प्रसन्ना धर्माणि देवि सकलानि सदैव कर्माण्यत्याधृता प्रतिदिनं सुखकरोति स्वर्गं प्रयाति च भवती प्रसादा लोकत्रये विफलदा ननु देवि तेन दुर्गे स्मृता हरसि बीजमशेषजन्तो स्वस्ते स्मृता मतिमतीव शुभां ददाति दारिद्र्यदुःखभयहारिणि कात्वदन्या सर्वोपकारकरणाय सदार्थचित्ता येभिर्हते जगदुपै सुखं ददेते कुर्वन्तु नाम नरकाय चिदाय पापं संग्राम मृत्युमधिगव्यत्या दिवं प्रयान्तो मन्वेति नूनमहितान् विनिहन्ति देवी दुष्टेव किं न भवते प्रकरोति भस्मा सर्वासुरा नरिषु यत्प्रहिणेषु रुद्रं लोकत्रयान्तरिपोऽपि ईशस्त्रपूरा इत्थं मतिर्भवति तेष्वेषु साध्वी खड्गं प्रभानिकर विस्फुरणे स्फुतोग्रे शूलाग्रकान्तिनिहनेयः दृशोऽसुराणां यन्नागता विलयमंशुमतिन्दु खड्गं योग्याननं तव विलोकयतां तदेत गुरुवृत्तशमनं तव देविशीलं रूपं तदेत आदविचिन्त्यमतुल्यमन्ये वीर्यं च हन्त्रो ऋतदेव पराक्रमाणां वैरिष्टविप्रकटिदैव यदा त्वयेत्वस्तं पूर्णोपमा भवतस्य पराक्रमस्य रूपं चिन्तु वयकार्यहिति हारिपुत्रं चित्ते कृपा समरनिष्ठुरतां च दुष्टं त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन आतमुदया समर मूर्धनिहे देवि त्वा नीतं दिवं रिपुगणं वयमाप्यवासा अस्माकमन्न दसुरारिभुवं नमस्ते शूलेन पाहिनो देवी पाहि खड्गेन चाम्बिके घण्टासुनेन न पाहि चापज्जानी सुनेसा भाचां रक्षार्धी चामचा खण्डिके रक्षदक्षिणे भ्रमणे नाथशूलस्यान्तरस्यां देश्वरे सौम्यानि यानि लोकानि त्रैलोक्या विचरन्ति ते यानि चाद्यन्तघोराणि त्रैरक्षास्मन्ता भुवं खड्गशूलगदादीनि यानि चास्त्राणि देम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्षपर्वता ऋषि उवाच एवं सुता श्रीर्देवी कुसुमेर्नन्दनोद्भवे अर्चिता जगदां दात्री तथा गन्धानुलेपने भक्त्या समस्ते सिद्धे देवी धूपे सुपिता समस्तात् प्राणतां सुरां देवी उवाच वियतां दृशा सर्वे हृत्मत्तोभिः आवाञ्छितं देवावूचो भगवत्या कृतं सर्वार्गिञ्चिदवशिष्यते एवं निहता शत्रो अस्माकं महिषासुरा यदि चापि विरोध्यया स्वयास्माकं महेश्वरे संसदा सुहृदाकं नो हिंसेता परमापदा यश्चवत्या स्तवीराभिः स्वां स्तोष्यत्यमवात्मने तस्या दिविर्मध्ये
दारादि संपदं बुद्धये तत्प्रसन्नाता भवेता सर्वदम्बिके ऋषि उवाच इति प्रसादितो देवे जगतोत्तेजका तथा पुनः तदेत्युक्ता भद्रकाली बभूवान्तर्हिता नृपा इत्येतात् प्रतिदम्बोपम्भूता सायता पुरा देवी देवश्चरीरेभ्यो जगत्प्रहिदेशिनी पुनश्च गौरीदेहा सा समुद्भूता यथा वधाय दुष्टदैत्यानं ददाशुम्भनिशुम्भयो रक्षणाय च लोकानां देवानोपकारिणे धनुर्संग्रामया ख्यातं यथा वत्सयामि ते श्रीमार्कण्डेयपुराणे स्मरणिकावन्यन्तरे देवी महात्म्ये चक्रागमा चतुर्थोऽध्यायः सत्या सन्तु यजमानस्य कामाः महामन्त्रस्यात्मजरस्यार्दृशेन चन्दः महासरस्वती देवता स्वतुगुणरूपे भीमाशक्ते परामरे बीजं कीलकम् ॐ सुरत्वं सामवेदमूर्ते महासरस्वते वसादित्यर्थे जपे विनियोगः घण्टाशूलहनान्यं जले चक्रं धनुस्सायकां हस्ताब्धेर्ददान्ते घनान्तविलसच्चित्तां वितुल्यप्रभां गौरीदे समुद्भवान् त्रिगता मातारभूतां महापूर्वामत्र सरस्वती मनभुजे शुम्भाय दैत्यर्दिनी ॐ क्लीं ऋषि उवाच ॐ नमश्चण्डिकायै जयत्वं देवी चामुण्डी जयभूतापहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते ॐ क्लीं नमश्चण्डिकायै ॐ क्लीं ऋषि उवाच व्राजुम्बाभ्यां सुराभ्यां देवते त्रिलोक्यं यज्ञभागाचार्ता मदबलाश्रिया त्वमेवाश्रियतां तद्वद्विकारां तदेन्दुवं कुबेरामता याम्यां चक्राते वरुणस्य च त्वमेव पवनर्धिं च चक्रनिकर्म च ततो देवा विनिर्भूता दुष्टराज्या प्राजिता हताधिकारास्ताभ्यां सर्वे निराकृता महासुराभ्यां तां देवीं संस्वारं जवनाजिता तयास्माकं वरोत्व यदा वर्तुस्थिता किला भवतां नाशयिष्यामि तुक्षणा परमापदा इति कृत्वा मतिं देवा हिमवन्तमगेश्वरं जगत्पत्रातो देवी विष्णुमायां कृत्वा देववारावुच नमो देवे महादेवे शिवाय मम प्रकृत्ये रुद्राय नेता पडदास्पदा ॐ रुद्राय नमो नित्याय गौरीदात्रे नमो नमः कृष्णाय चन्द्रोऽग्निष्ठाय नमो नमः कल्याणे प्रदाद्ये देवते नमो नमः निरुद्धे भूतां लक्ष्मे शावरण्ये ते नमो नमः दुर्गाय दुर्गवाराय सावाय सर्वकारिणे जाते दैव कृष्णाय दुर्गाय नमः ज्ञाते रौद्राय हस्तस्ते नमो नमः प्रतिष्ठाय दिवे ते नमो नमः या देवी सर्वभूतेषु विष्णुमाय नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु चेतने द्वितीयते नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु विधिरूपेण नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु दारूपेण नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु तुष्टारूपेण नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु मध्यारूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु शब्दारूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु कांतिरूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु स्फुटिरूपेण संस्थिता नमस्तस्ते नमस्तस्ते नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्ते नमस्तस्ते नमो नमः इंद्रियाणाम् अधिष्ठाते भूतानां कर्तव्यशा भूतेदं तस्मै व्याप्ते देवी नमो नमः रूपेण या कृतानि तद्भाव्यास्ता नमस्तस्ते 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 नमो नमः सुधा सुरेर्वमेष्टं क्रिया
तथा सुरेन्द्रेण प्रियंश्रे उदागोदानावेश्वराणभद्रां या साम्प्रतां चोद्धे रस्माभिरीषिता सुरेर्नमस्ते या चापुतामेव दिवासनपापदो श्री शिववाचा एवं तवायुक्तानां देवानां तत्रवारते नातमभ्यायोतो ये जन्मभ्यां वृन्दना साब्रभ्रां सारुद्धावीर्माराधो भगवद्भेस्तु यदे प्रजा शरीरा कोटा कष्टास्यात्भूता अवीक्षिवा स्तोत्रं ममेत यदे शम्भदैत्यादिवासरे देवे समेते मरे शुम्भेनापराधिते शरीरकोशाद्यस्तस्या पार्वत्यानि तथाम्बिका कौशिके नमस्ते शोतो लोकेषु गीयते तस्यामि निर्गतायां कृष्णाभूत्पार्वती कालिकेय कालिकेति समाख्यातं हिमाचलकृताश्रया ततोऽम्बिका परं रूपं विप्राणां सुमनोहरां अदर्शदण्डो मण्डच्च वृत्यो शुम्भयो ताभ्यां शुम्भ अया चाख्यातार्देवात्मनोहरा कार्तिते स्त्रीमहाराजा वासयन्ति हिमाचलं नैवतादृक्कलिश्लोकं दृष्टं केनादिदुत्तमं न्यायतां ख्यातो देवी गृहत्यां सुरेश्वरा श्रीरत्नां देवाचार्ये द्योतयन्ति दृष्टिजा भागदृष्टे दैतेन्द्रादाभवान् दुष्टमर्हते यानि रत्नानि मणियो गजाश्वादीनि प्रभो त्रिलोक्येतु समस्तानि साम्प्रतन्नं भातिगृहे ईरावरत्नं पुरन्दरा फले जाता महाभागराजने महामाया महादीपा महाशक्तिमानते महाभोगामेश्वर्या महावीर्या महाबला महाबुद्धिर्महाजिद्धिर्महायोगेश्वरेश्वरे महारुद्रा महामन्त्रा महाइन्द्रा महाधरा महायावती महाराध्या महावैभवपूजिता महेश्वर महाकल्पा महाकालीराजने महाकामी शमीशे महादेवकुण्डले चतुष्शक्तिविदाराढ्या शक्तिकलामेहे महाचतुष्कोटियोगिनीगणसेविता मनविद्या केन्द्रविद्या मन्त्रमध्यका चारुभागा महाकादाशंकराधरा चराधर्मनाथा रक्तबीजं महास्वामी सजातीहृदयाभिध्यासवा पंचप्रेतसनाधीना पंचब्रह्मस्वरूपिणे जन्मे प्रमानन्दा विद्यानागररूपिणे ज्ञानाध्यात्मदेरोपाधर्माधर्माभिवर्जिता विश्वरूपा जागरणे सुपद्ये सुधार्तिका सुप्ता प्राज्ञान्तिका सुजान्तिका नित्यगते ब्रह्मरूपा मुक्ति गोविन्दरूपिणे संहाररूपा तिरुपतिश्वरे सदा शुभावासाकालिकटपरायणा मानमण्डलमध्यस्था विश्वपालने पद्मासनाभूते पद्मनाभासोदरे विमोचने संप्रदाये च भाषाण्डस्त्राजानामोचिका तापत्र्याच संक्लप्तात्मल्लादुरदन्तिका तरुणीतावधानाभ्यामसंजातमोर्वः चिते तत्परत्याकाशदे कलवारणे स्वात्मानन्दने भूतात्माजामसंसन्तते अनावृत्यते रोगाविश्यं देवदेवता मध्यमावैक्रे रोगावर्तमानरहन्तिका कामेशुला प्राणनाडी तत्यागामोचिता शृङ्गारपुरं पूर्णाधिराजालविदर्पिता वोद्गानविद्यावन्दमण्डलवाक्ये जहो यागक्रमाराध्यारहस्तपिता सत्यप्रसादने विश्वासास्ते शान्तिवर्तिता षडङ्गदेवतायुक्ता शाकुन्यामणिपूरिता नित्यपिन्नानिर्माणवानाधिराजने नित्या षोडशिका रूपास्ताजने प्रभावते प्रभारूपावसिद्धामणीश्वरे मूलप्रतिरव्यक्ता भक्तावित्तस्वरूपिणे यामदेवीकाराविद्याविद्यास्वरूपिणे महाकामेशनिनामूलाधाररूपिणे भक्ताहारनमो
वेदा भानुद्वांते शिवदोषे शिवाराध्या शिवमूर्ते शिवंकरे शिवप्रिया शिवपराशक्ते चाष्टभुजा अप्रमेयानुप्रकाशावनो वाचावगोदरा चिच्चक्तिचेतनामुभाद्रचेतनात्मिका गायत्र्यात्मिका प्रणेवामजेश्वरे पंचैश्वर्या पंचाशेन पंचादिशायते पंचमी पंचभूतेषु पंचशक्त्योपचारते शाश्वती शाश्वती शुद्ध्या सर्वदा सम्मुखनिते जराधरसुता धन्या धर्मदे धर्मवर्तने लोकाजिता गुणातीता सर्वातीता समाश्रिका बन्धुका कुसुमप्रश्चाबालादिता विनोदने सुमङ्गले शुभकरे शुभे शान्त्याद्वादने स्वाचनत्रा प्रीता शोभना सुतमानता हिन्दु सर्वप्रथम दुर्गा पुरुषा त्रिपदामिका दशमध्राधमाराध्या त्रिपदा शिवशङ्करा देवा चरितवरुत्रा बोधिस्तास्ता भूया भेषयन्ते मया सोऽहं नमद्धियो विवत्सधिय प्राणिधिये शृणोत्युक्तम् अमन्तगोमान्तपश्यन्तिश्रुतिश्रुतत्सब्धि वन्दे वदामि अहमेव त्वयमिदं वदामि दुष्टं देवेभिर्मानुषेभिः यं कामये तं तमुग्रं करोमि तं ब्रह्माणं नमृषिं तं सुमेधाम् अहं रुद्राय तनुराधनो मे ब्रह्मद्विजयरवे अंतवावो अहं जनाय सर्वदं गृहाम्यहं द्यावा पृथिवी आविवेश अहं सुगे वितरमस्य मूर्धं मम योनिरस्वान्तः समुद्रे ततो वितिष्ठे पुरान् विश्वोदयात् ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपते ब्रह्मणाधिपते ब्रह्मा शिवो मे अस्तु सदा शिवो सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वते श्रीलक्ष्मी वरलक्ष्मी च प्रसन्न मधुसुमदाङ्कुशो वाचमवीजमुद्रां गिरेमहं त्रिं कमलासनस्तां बालार्ककोटिप्रतिमां त्रिनेत्राग्निमाद्याभुवनेश्वरी श्री महाकालीर्मः महालक्ष्मीर्मः सरस्वती दुर्गा परमेश्वरीर्मः यज्ञेन यज्ञमयितं तदेवास्तानि धर्माणि प्रथमान्यातन्न ते हनाकं महिमानसतं तयत्र पूर्वे साध्या सन्ति देवाः श्री पंचदुर्गा परमेश्वरे महावेदोक्त स्तोत्र पुष्पाञ्जलिं समर्पयामि पुष्पाञ्जलिं समर्पयामि
ध्रुवं विश्वमयं जगद्ध्रुवो राजा अमिषामयं ध्रुवं दय राजा वरुणो ध्रुवं देवो बृहस्पतिः इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् निराञ्जनं दर्शयामि सर्वमेव जयनात्मोति सर्वं जयते ओम पावकान सरस्वते वादे विर्वादे यज्ञं वत्वदियावतः चोदेत्रे दुर्दानां चेतं ते समतेनां यज्ञं दते सरस्वते मोहर्णः सरस्वते पदे चेतुकेतुना धियो विश्वा विराजते या गङ्गोर्यासने वाले या राकाय सरस्वते इन्द्राणी मक्वभूतये वरुणानीं स्वस्तये सकुतमुदितपुनापरं तो यत्र धीर मनसा वाचमकृत अत्रासकाय दक्षामि जानते वज्रेश लक्ष्मीर्निहितादिवासे गौरीर्निहत्तदासमित्रमण्डलमध्यवर्ति नारायण सरसातरसन्निविष्ट हेयुरवान् मकरकुण्डलकिरीटे हरिहरेरण्ययोमुपत्रिता शङ्खचक्रः सूर्यनारायण स्वामिने नमः प्रार्थयामि हरशम्भो महादेव विश्वेशामरवल्लभ शिवशङ्कर सर्वात्मा नीलकण्ठा नमोऽस्तुते सोमनाथेश्वराय नमः प्रार्थयामि नमो देवी महादेवी शिवाय नमः नमः प्रकृते भद्राय यदा प्रणदास्पदा रौद्राय नमो नित्याय गौरी दात्रे नमो नमः ज्योत्स्नाय चेन्द्रोपिण्ये सुखाय सदन्नमः जय रुद्रे विरूपाक्षे जयाधीते रम्यते जय कल्याण सुखदे जय मंगलदे शिवे जय सिद्धामनिन्द्रादे वन्दिताङ्ग्रे सुरोरुहे जय विष्णु प्रिये देवी जया भूते विभूतिते जय रत्नामृतिभ्यादे जया हेम विभासिते जय बालेन्द्रतिलके त्र्यम्बके जय वृद्धिते सर्वलक्ष्मी प्रदे देवी सर्वरक्षा प्रदापव धर्मार्थ काम मोक्षाख्या सर्वर्गबलप्रदे शैलपुत्रे नमस्ते तो ब्रह्मचारिणे नमः कालरात्रे नमस्ते तो नारायणि नमोस्तुते मधुकैटवहारण्ये नमो महिषवर्धिने धूम्रलोचन निर्नाशे चण्डमुण्ड विनाशने रक्तबीजपदे देवे निशुम्भासुरनाशने नमः शुम्भासुवारण्ये त्रैलोक्ये प्रदे नमः देवी देहि परं रूपं देवी देहि परं सुखं धर्मं देहि धनं देहि सर्वकामाश्च देहि मे सुपत्रान् पशून् कोशान् सुक्षेत्रान् सुखानि च देवी देहि परं ज्ञानमेह मुक्तिसुखं कुरु या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति संस्थिता नमस्तस्यै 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 नमो नमः गणदानां तत्त्वं देवी विश्वाप्तिहारिणे त्रैलोक्यवासिनामे ते लोकानां वरदाभव शङ्कार्यापशरवन्नगरां त्रेत्रां दिक्नेतरां सुकलयां रसत्करेटां सिंहस्थितां चतुरसिद्धनचान्तिदुर्गां दूर्वानिभां दुर्गवर्गरां नमामि यथा सम्पूजिता पुष्पे गन्धधूपाभिवेच्यतां ददाति वित्तं पुत्रां च मतिं धर्मे तदां शुभां श्री महाकाली महालक्ष्मी मातृत्वां दुर्गा परमेश्वरे नमः वेदोक्त स्तोत्र पुष्पाञ्जलिं समर्पयामि सरि यजमानरे ಕೋಟಿ ದಿನ ಮಾತು ದೇವಿಡ ನಮ್ಮ ಪ್ರಾರ್ಥನವಂತಂದ ಒಂಜಿ ಗ್ರಹದ ಮಾತು ನಿರ್ಮಾಣವಂತದ್ದು ಆ ಗ್ರಹಟ್ಟು ಕೊಳ್ಳುನಗಾರಡು ದಾದಾಂಡ ವಿಷಗಳಿಗೆನೋ ಅಥವಾ ದಾದಾಂಡ ಅಶುದ್ಧಿಯೋ ಅಥವಾ ಈ ಗ್ರಹಟ್ಟು ದಾದಾಂಡ ಕಟ್ಟಲ ಕಾಲದ ಇರುಮುಟ ದಾದಾಂಡ ಹೆಚ್ಚು ಕಮ್ಮಿ ಆದಿತ್ತು ನವಿನ ಮಾತು ಪರಿಹಾರ ಅವರು ಬಂದದ್ದು ಕೋಟಿ ದಿನ ಆಚಾರ್ಯ ಮೇಸ್ತ್ರಿಗೆ ಇರದೆ ಇಲ್ಲನ ಮಾತು ಗುರುತಿತ್ತೊಂದು ವಿಶೇಷತವಾದ ಸುಸ್ತು ಪುಣ್ಯಾವಾದನ ಬರುತ್ತರವಾದ ವಾಸ್ತು ಪೂಜೆ ವಾಸ್ತು ಬಲಿ ಇಂದ್ರ ದಿಕ್ಪಾಲಿಕ ಬಲಿಪ್ರದಾನ ಮಾತ ಮುಲ್ಪ ಒಂದು ಇನ್ನಿತಿನ ಪಲ್ಯಗಾಂಡೆ ಸೂರ್ಯ ಉದಯಾಯ ಬಕ್ಕ ಮಹಾಗಣಪತಿಯ ಪ್ರೀತ್ಯರ್ಥವಾದ ಗಣಹೋಮಪೂರ್ವಕವಾದ ಅಂಚನೆ ಆ ಲಕ್ಷ್ಮೀ ಸಹಿತ ಸತ್ಯನಾರಾಯಣ ದೇವರ ಪೂಜೆ ವಿಶೇಷತವಾದ ನಮ್ಮ ನಿತ್ಯಲ ಆರಾಧನೆ ನಿತ್ಯ ಕೊರಗಜ್ಜಲ್ನ ಆ ನೂತನ ವಾಂಚಿತ್ಯ ಪೀಠ ಮಧ್ಯಳು ಬಿಂಬ ಪ್ರತಿಷ್ಠಾಪನೆ ಕಲಶಾಭಿಷೇಕ ಪ್ರಸನ್ನ ಪೂಜೆ ಮಾತ ಮುಲ್ಪ ಒಂದು ಸಭೆಗೆ ಸರಿಯಾದ ಬೇರು ವೆಚ್ಚಾದ ಉಕ್ಕಾರದು ಐದು ಬಕ್ಕ ಸತ್ಯನಾರಾಯಣ ಪೂಜೆಯ ಭಕ್ತಿ ಶ್ರದ್ಧಾಪ್ರಸರವಂತಹ ಒಂದು ಅಂದಿನ ಮಧ್ಯಾಹ್ನ ಇವತ್ತಿನ ಅನ್ನ ಸಂತರ್ಪಣೆ ಬಿನ್ನರಿಗೆ ಮಾತ್ರ ಯಥಾಶಕ್ತಿ ಅನ್ನ ಸಂತರ್ಪಣೆ ಮಾತ್ರ ಒಂದು ಆ ಮಧ್ಯಾಹ್ನದ ಕಾರ್ಯಕ್ರಮ ಮಾತ್ರ ಪೊರುಳು ನಿರ್ವಿಘ್ನವಾದ ಧನಪಾದಿ ಕೊಡ್ತೇನೆ ಆ ನಿಮಿತ್ತವಾದ ಆ ಇಚ್ಛಾಜಾನ ಕ್ರಿಯಾಶಕ್ತಿ ಸ್ವರೂಪಿಯಾಜಿತ್ಯ ಮಹಾಕಾಳಿ ಮಹಾಲಕ್ಷ್ಮಿ ಮಹಾಸರಸ್ವತಿ ದುರ್ಗಾ ಪರಮೇಶ್ವರಿನು ಆ ಗಂಡಲ ಮಧ್ಯೊಡಲ ದೀಪ ಮಧ್ಯೊಡಲ ಯಥಾಶಕ್ತಿ ಸ್ವಸ್ತಿಕಾ ಮಧ್ಯೊಡಲು
ಪೂಜೆ ಮಾಡ್ಕೊಳ್ಳೋ ಬಣ್ಣದ ದೇವರ ನಮಗೆ ಗೇಳ ಕೊರಿಯರು ಭಕ್ತಿ ಶ್ರದ್ಧಾಪರಸ್ಥರವಾದ ಆ ಎನ್ನಿತ ದಿನ ಸ್ವಲ್ಪ ಮಾತ್ರ ಇಂಗ್ಲ ಪೂಜನ ಮಂತದ ಮಂತಿನ ಪೂಜೆದ ಆತರ ಆ ಕ್ಷಮಾ ಸಮುದ್ರಾಂಚಿತೆ ದುರ್ಗಾ ಪರಮೇಶ್ವರಿ ಆ ಸಾನ್ನಿಧ್ಯವರ ಸಂತೋಷವನ್ನು ಸ್ವೀಕಾರ ಮಂತೊಂದು ಪ್ರಪ್ರಥಮವಾದ ಈ ಗ್ರಹ ಕೃತ್ಕಡಿತಾದಾಂಡ ದಶದೋಷನೋ ಕೃತ್ರಿಮಾದಿ ವಾದಕ ದೋಷನೋ ಅಥವಾ ಸುಖೇರ್ದೋ ಬ್ರೇಕಿಯರ್ದು ವರ್ಪನ ಮಾಂತ್ರಿಕ ಯಾಂತ್ರಿಕ ತಾಂತ್ರಿಕವಾದ ವರ್ಪನ ಕ್ಷುದ್ರ ದೋಷ ಇತ್ತನಲ್ಲ ದೇವರ ವಿನುವಾದ ಪರಿಹಾರ ಪೂರ್ವಕವಾದ ಈ ಗ್ರಹಣ ರಕ್ಷಣೆ ಮಂತುವರು 5 ಪಕ್ಕ ನಮ್ಮ ಸಂಸಾರ ಸುಕುಟುಂಬ ಜೋಕ್ಲಿಗೆ ವರ್ಪನ ಆಧ್ಯಾತ್ಮಿಕ ಆದಿಭೌತಿಕ ಆದಿದೈವಿಕ ನಮ ಜನಿತ ತಾಪತ್ರಯಲ್ವುಂಡ ವಿನುವಾದ ಪರಿಹಾರ ಪೂರ್ವಕವಾದ ಬರ್ಪಣ ಗ್ರಹಚಾರ ಕಷ್ಟಾವುಡು ಮೃತ್ಯು ತುಲ್ಯ ವಾಂತಿ ದೋಷಾವುಡು ಅಥವಾ ಶರೀರ ಬರ್ಪಣ ಆದಿವ್ಯಾಧಿ ರೋಗೋಪದ್ಧತಿ ಇತ್ತನಲ್ಲ ದೇವರ ವಿನುವಾದ ಪರಿಹಾರ ಪೂರ್ವಕವಾದ ನಮ್ಮ ಮರ್ಪಣ ವೃತ್ತಿ ಕ್ಷೇತ್ರ ವ್ಯವಹಾರ ಕ್ಷೇತ್ರ ವರ್ಪಣ ವಾಂತರದ ವಿಘ್ನನು ಅಡೆತಡೆ ಇತ್ತನಲ್ಲ ಅವೆಲ್ಲ ಪರಿಹಾರ ಪೂರ್ವಕವಾದ ನಮ್ಮ ಕೈತಿರ್ತ ವಿನ್ಪನ ಜನಕಲಿಗಳ ಜ್ಞಾನಶಕ್ತಿಲ್ಲ ಆರೋಗ್ಯವಾಗ್ಯಲ್ಲ ಐಕ್ಯಮತ್ತಲ್ಲ ಒಮ್ಮತದ ಬುದ್ಧಿಲ್ಲ ಅನುಗ್ರಹಪೂರ್ವಕವಾದ ಅಂಜನ ಸಂಸಾರ ಜೋಕ್ರಬಾಲ್ಯ ಕಲ್ಪನಾ ವಿದ್ಯಾಭ್ಯಾಸಗಳ ವರ್ಪಣ ವಾಂತರದ ಪ್ರತಿಬಂಧಕ ದೋಷ ಇತ್ತರ ಅವೆಲ್ಲ ಪರಿಹಾರ ಪೂರ್ವಕವಾದ ಕಲ್ಪನಾ ವ್ಯಾಸಂಗಗಳು ಅಭಿವೃದ್ಧಿ ಆಗಲಕ್ಕನೆ ಆ ಜೋಕಲಿಗಳ ಜ್ಞಾನಶಕ್ತಿಲ್ಲ ಆರೋಗ್ಯವಾಗಿಲ್ಲ ಅನುಗ್ರಹಪೂರ್ವಕವಾದ ಸಂಸಾರ ಸುಕುಟುಂಬ ಮಾತರಿಗಳ ಸುಖ ಶಾಂತಿ ಆಯುಷ್ಯ ಆರೋಗ್ಯ ಸೌಭಾಗ್ಯ ಸಂಪತ್ತು ನೆಮ್ಮದಿದ ಜೀವನನು ಅನುಗ್ರಹಪೂರ್ವಕವಾದ ನಿಖಲ ಭವಿಷ್ಯದ ಮನಸ್ಸಿನ ಸಂಕಲ್ಪದಾದುಂಡ ಅವಿರ ಮಾತ ಕೈಗೂಡಿಸಾವುಡು ಅಂತಿನ ಆ ಮಂತಿನ ಪೂಜೆದು ಆ ಮಹಾತಾಯಿ ಸರ್ವೇಶ್ವರಿ ಆಗ ಸಾನ್ನಿಧ್ಯಡು ಸಂತೋಷಡು ಸ್ವೀಕಾರ ಮಂತೊಂಡರಿಗೆ ಸಂಸಾರ ಈ ಗ್ರಹಟ್ ಎಡ್ಡೆ ಮಂತು ನಡಬಾದ ಹುರಿಯಲಿಗೆ ಪರಪಾವಿದ್ಯವಾರ ಆ ಗ್ರಾಮದ ಸೋಮನಾಥ ದೇವರಿಗೆಲ್ಲ ಆ ನಿಮಿತ್ತವಾದ ಮಂತಿನ ಪೂಜೆರಿದ ಆ ದೇವರ ಪರಿಪೂರ್ಣವಾದ ಸ್ವೀಕಾರ ಮಂತೊಂದು ಸಂಸಾರ ಮಾತ ವಿಶ್ವದ ಎಡ್ಡ ಮಂತು ನಡಬಾದ ಪರಪಾವಿದ್ಯವಾರ ಆ ದುರ್ಗಾ ಪರಮೇಶ್ವರ ಸಾನ್ನಿಧ್ಯಗೂ ಸೇರಿತ್ತಿನ ನಮೋ ದೇವಿ ಮಹಾದೇವಿ ಶಿವಾಯ ನಮಃ ನಮಃ ಪ್ರಕೃತಿ ಭದ್ರಾಯ ನೇತಾ ಪ್ರದಾ ಸದಾ ಸಂಪೂಜಿತಾ ಪುಷ್ಪೇ ಗಂಧಧೂಪಾ ವಿವೆಚ್ಚದ ದದಾತಿ ವಿತ್ತಂ ಪುತ್ರಾಂ ಚ ಮಜಂ ಧರ್ಮೇ ದದಾಂ ಚ ದುರ್ಗಾ ಪರಮೇಶ್ವರಿ ನಮಃ ಪ್ರಾರ್ಥನಾಂ ಸಮರ್ಪಯಾಮಿ ದುರ್ಗಾ ಪರಮೇಶ್ವರಿ ದೇವರ ಪಾದಾರವಿಂದಕ್ಕೆ ಗೋವಿಂದ अन्यदां धनं नास्तिमेव धर्मः तस्मात् प्रार्थभावेन रक्षरक्षपरमेश्वरे प्रदक्षिणोत्तारं समर्पयामि प्रसन्नार्घ्यं करिष्ये कात्यायनादित्यज्ञापुमादिवितनोदृत्येवचौर्यात् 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 प्रसन्नार्घ्यं समर्पयामि पुनः पूजां करिष्ये दानं समर्पयामि आवाहयामि आदरं समर्पयामि स्वागतं समर्पयामि राज्यं समर्पयामि अर्घ्यं समर्पयामि आदिभयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि महाभृतां समर्पयामि गन्धां धारयामि क्षतां समर्पयामि पुष्पाणिं समर्पयामि नामभूतां समर्पयामि धूपम् आग्रापयामि दीपं दर्शयामि नैवेद्यात् दुर्गा परमेश्वरी नमः श्रीमधुरा राजगुणोपहार महानैवेद्यं निवेदयामि अमृतोपस्रवते स्वाहा ॐ प्राणाय स्वाहा प्राणाय स्वाहा दुर्गाधरोपी महालक्ष्मी नमः भवत्वावाहिष्यावाहयामि महासरस्वती नमः दुर्गाधरोपी महासरस्वती नमः भवत्वावाहिष्यावाहयामि आवाहनाते महाकाली नमः इदन्ते अर्घ्यं महाकाली नमः इदन्ते अर्घ्यं महाकाली नमः इदं ते अर्घ्यम् अस्तु अर्घ्यम् महालक्ष्मी नमः इदं ते अर्घ्यम् अस्तु अर्घ्यम्
महालक्ष्मी महादंते ब्रह्मस्त्वज्जं महालक्ष्मी महादंते ब्रह्मस्त्वज्जं ओम महासरस्वती नमः महासरस्वती नमः इदं ते अर्घ्यम् अस्तुवज्जं महासरस्वती नमः इदं ते अर्घ्यम् अस्तुवज्जं ओम इदं ते अर्घ्यम् अस्तुवज्जं महाकाण्डे नमः इदमिदमासनं इदमिदमासनं सुखासनं इदमिदमासनं सुखासनं महालक्ष्मी नमः महालक्ष्मी सुखासनं महालक्ष्मी नमः इदमिदमासनं सुखासनं महासरस्वत्यै नमः इदमिदमासनं सुखासनं इदमिदमासनं सुखासनं ओम सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोस्तुते ओम आयने देवरायणे दूर्वाणो हन्तपुष्पिणे अम्मा पूर्तित्ताय आयने देवरायणे दूर्वाणो हन्तपुष्पिणे प्रदाक्षमदलिकानि समद्रस्य विरायणे आयने देवरायणे ओम सरस्वती प्रीतिकरं शुभम यस्मात् सर्वदानेन अतः शांति प्रयत्नमे प्रयच्छतो नन दक्षिणे हिरण्यगर्भगर्भस्थं ओम अनंत पुण्यप्रदमतः शांति प्रयत्नमे प्रयच्छतो हिरण्यगर्भगर्भस्थं यजमानस्य कुटुम्बे बाधिता स्थलबाधिता शरीरबाधिता दुर्गा शापगोत्तराः पूजाराधिता शास्त्रीयमस्तिर्भवन्तः भवन्तौ नमस्कारः शास्त्रीयमस्तु दम्पत्योः दीर्घायुष्याभिवृद्धिरस्तु मनस्सङ्कल्प सिद्धिरस्तु अभी मोदी जनते सुख शांति आयुष्य आरोग्य ನೆಮ್ಮದಿದ ಜೀವನ ಮನುಷ್ಯನ ಪ್ರವರ್ತನೆ ಅಭಿವೃದ್ಧಿ ಮನಸ್ಸಿನ ಇಷ್ಟಾರ್ಥ ಮಾತ ಕೈಗೂಡ್ತಾ ಒಂದು ಸಂಸಾರ ಕುಟುಂಬ ಜೋಕರಿ ಮಾತರೆಗಳ ಐಕ್ಯಮತ್ಯ ಒಮ್ಮಕ್ಕದ ಬುದ್ಧಿ ಸಹಬಾಳ್ವ ಲೋಕನ ಯೋಗವಾದ್ಯ ಅಂತಿಮ ಸೇರಿಸಿ ಜನಕುಲ ವಾಂತರದ ಅಪರಾಧವಂತನಲ್ಲ ಐಕ್ಯಲ ಕ್ಷಮೆಯನ್ನು ಕೊಟ್ಟು ಸಂಸಾರದ ಮಾತು ಯಜ್ಞಮಂತರ ಪಾವತಿಗಾರ ಗ್ರಾಮದೇವರಿಗಳ ಕುಲದೇವರಿಗಳ ಕುಲದೇವರಿಗಳ ನಿಖರ ಆರಾಧನೆಯ ಕುಲದೇವರಿಗಳ ಅಂತಿನ ಇಷ್ಟಾಧಾನ ಕ್ರಿಯಾದಿತ್ಯತೆ ದುರ್ಗಾ ಪರಮೇಶ್ವರಿಗೆ ಸೇರಿದ್ದ ಹರಿವಾಣ ಸಮೇತ ದುರ್ಗಾ ಪರಮೇಶ್ವರಿ ಸೇರಿದ್ದ ಪ್ರಯಾಣ ವಿದ್ಯೇನ ಪುಣ್ಯೇನ ಸಪುಣ್ಯವಾನ್ ಭವ ಸತ್ಯಾದ ಕೈತೆ ನೀರಮಲ್ಪಡೋ ಕಾಯರ್ ಭಾಷಾ ಪ್ರಸಂಗ್ರೆ ಬಾಬುರಾಧನಾ ಬಾಬು ಬಾಬಾ ಕರೋಮಿ ಯಜ್ಞ ಸಕಲಂ ಪರಸ್ಮೈ ನಾರಾಯಣಾಯೇತಿ ಸಮರ್ಥಯಾಮಿ ವರ್ತಮಾನೆ ವ್ಯವಹಾರಿಕೆ ಪ್ಲವನಾಮ ಸಂವತ್ಸರಸ್ಯ ಉತ್ತರಾಯಣೆ ಹೇಮಂತ ಋತೋ ಚಾಬೇರಿಗೆ ಮಾರ್ಗೀಶರ ಮಾಸೆ ಶುಕ್ಲ ಕೃಷ್ಣಪಕ್ಷದ್ಯಾಃ ಪಂಚಮ್ಯಾಂ ತಿಥೋ ಭಾರ್ಗವಾಸರೆ ನಿಶಾಕಾಲೆ ಆಚಾರ್ಯಮುಖೇನ ಕಾರೇತ ಪಂಚದುರ್ಗಾ ಪರಮೇಶ್ವರಿ ದಿವ್ಯ ಚರಣಾರವಿಂದಯೋ ಪ್ರೀಯತಾ ತತ್ತತ್ ಬ್ರಹ್ಮಾರ್ಪಣಂ ಭವತೋ ಓಂ ಅಚ್ಯುತಾಯ ನಮಃ ಅನಂತಾಯ ನಮಃ ಗೋವಿಂದಾಯ ನಮಃ ಅಚ್ಯುತಾಯ ನಮಃ ಅನಂತಾಯ ನಮಃ ಗೋವಿಂದಾಯ ನಮಃ ಅಚ್ಯುತಾಯ ಅನಂತಾಯ ನಮಃ ಗೋವಿಂದಾಯ ನಮಃ ಹರಾಯ ನಮಃ ಬಡಾಯ ನಮಃ ಶಿವಾಯ ನಮಃ ದೇಹಿಗೆ ಪರಮೇಶ್ವರಿ ದೇವರಿಗೆ ನಮಸ್ಕಾರ ಬಲೆ ಅಡ್ಡಪೊಳ್ಳೆಗೆ ಪ್ರಸಾದಂ ದೇಹಿ ಸುಪ್ರಸಾದೋ ಓಂ ಪ್ರಸಾದಂ ದೇಹಿ
Thank you.